सर्वेभ्यः लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अस्मिन् अध्याये अस्माभिः अत्सन्धिप्रकरणे शिष्टाः त्रयः सन्धयः पररूपं सवर्णदीर्घः पूर्वरूपम् इत्येतेषाम् अध्ययनं क्रियते। अपि च प्रकृतिभावस्य अध्ययनं क्रियते इति उक्तम्। तत्र एतावता अस्माभिः वस्तुतः 7 अपि स्वरसन्धयः अधीताः। प्रथमः यण् सन्धिः इको एणचि इति सूत्रेण दीयते। द्वितीयः अयादिसन्धिः एचो यवायावः इति प्रधानं सूत्रं वान्तो इ प्रत्यये अध्वपरिमाणे च इत्येतद्वयमपि अधीतम्। ततः एकः पूर्वपरयोः इति एकादेशाधिकारः आरब्धः। तत्र आदौ गुणसन्धिः आद्गुणः अवर्णादचिपरे पूर्वपरयोः गुणः भवति इत्यनेन गुणः अधीतः। ततः वृद्धिसन्धिः वृद्धिरेचि इति प्रधानं सूत्रम् एत्येधत्युट्सु उपसर्गादृतिधातौ इति सूत्रद्वयमपि दृष्टम्। तेन सह विशिष्टानि वार्तिकानि अपि ज्ञातानि। पञ्चमः सन्धिः अयं पररूपसन्धिः एङि पररूपम् इति सूत्रम् अवर्णान्तादुपसर्गाद् एङादौ धातौ परे पररूपं भवति इति प्रेजते उपोषति इति उदाहरणं दृष्टम्। शकन्ध्वादिषु पररूपं वाच्यम् इति वार्तिकं विद्यते। अस्मिन् गणे ये शब्दाः पठिताः तेषां सिद्धौ पररूपं भवति। ओमाङोश्च इति सूत्रमपि दृष्टम्। आत् ओमि आङि च परे ओम शब्दे आङ् इत्येतस्मिन् उपसर्गे च परे पररूपं भवति इति अनेन सूत्रेण उच्यते। तत्र शिवायों नमः इति ओम शब्दस्य उदाहरणं। शिवेहि शिव एहि तत्र एहि इत्यत्र आङ् उपसर्गः इहि इत्यत्र इकारेण गुणसन्धौ कृते अत्र आङ् उपसर्गः विद्यते। यः एकादेशः सः अन्तादिवद्भावेन आङ्त्वं प्राप्नोति। अतः तत्र आङ् अस्ति इति मत्वा अत्र पररूपं क्रियते येन शिवेहि इति रूपं सिद्ध्यति इति ज्ञातवन्तः। एतानि त्रीणि सूत्रद्वयं पुनश्च एकं वार्तिकं पररूपसन्धिं बोधयति। इतोपि कानिचन सूत्राणि सन्ति लघुकौमुद्यां न विव्रियन्ते। यथा कालं यत्र प्रसङ्गः भवति तदा केषाञ्चन विवरणं भवति। षष्ठः सन्धिः सवर्णदीर्घसन्धिः अकस्सवर्णे दीर्घः इति सूत्रम्। अकः सवर्णे अचिपरे सवर्णदीर्घः अर्थात् दीर्घः आदेशः भवति। सवर्णे परे दीर्घः इत्यतः सवर्णदीर्घः इति नाम दीर्घः आदेशः भवति। उदाहरणानि तु अत्यन्तं प्रसिद्धानि एव सवर्णदीर्घसन्धेः। अन्तिमः सन्धिः पूर्वरूपसन्धिः एङः पदान्तादति इति सूत्रम्। पदान्ताद् एङः एकारादोकाराद्वा ह्रस्व अकारे परे एचोयवायावः इति प्राप्तम् अयादि आदेशं बाधित्वा पूर्वरूपम् एकारः ओकारो वा आदेशत्वेन विधीयते। तत्र हरेव विष्णोव अग्नेत्र रामोऽपि इत्यादीनि उदाहरणानि दृष्टानि। वस्तुतः अनेन 7 अपि अच् सन्धयः व्याख्याताः। अग्रे प्रकृतिभावः उच्यते। प्रकृतिभावः इत्युक्ते केषुचित् स्थलेषु ये सन्धयः अच् सन्धयः पूर्वम् उक्ताः ते सन्धयः न भवन्ति।
पदं प्रकृत्या भवति। प्रकृत्या इत्युक्ते मूलरूपं यथा अस्ति तथैव तिष्ठति, तत्र सन्धिः न भवति इति प्रकृतिभावः उच्यते। प्रकृतिभावप्रकरणम् अत्रैव अच्सन्धिप्रकरणस्य एकः भागः। यतोहि प्रकृतिभावः इति अच्सन्धिषु एव, हल् सन्धौ वा विसर्गसन्धौ वा नास्ति, अच् सन्धीनाम् अभावः एव प्रकृतिभावः। अतः अच्सन्धिप्रकरणे एव तानि सूत्राणि उच्यन्ते। ततः पूर्वम् as a kind of a transition point, तत्र गो शब्दस्य विशिष्टानि कानिचन सूत्राणि सन्ति। गो इति शब्दः यथा अस्माकं संस्कृतौ गोः प्राधान्यम् अस्ति। The cow was the lifeline of all people in those days. अतः भाषायामपि वस्तुतः गो शब्दः अत्यन्तं मुख्यः। तत् सम्बद्धानि सूत्राणि अपि बहुधा सन्ति। तत्र गो शब्दस्य कदाचित् प्रकृतिभावः भवति, कदाचित् विशिष्टः अपरः आदेशः भवति। अवङ् इति कश्चित् आदेशः भवति, प्रकृतिभावः भवति। तद् द्वयं बोधयित्वा तदनन्तरं प्रकृतिभावप्रकरणम् आरभ्यते लघुसिद्धान्तकौमुद्याम्। तत्र गो शब्दस्य अवङ् इति आदेशः यदा विधीयते तत्र परिभाषाद्वयम् उच्यते ग्रन्थे। अत्र लघुकौमुद्यां तु केवलम् अस्मिन् प्रसङ्गे तयोः कथम् उपयोगः इत्येव उच्यते, किन्तु अयम् अंशः पाणिनीयव्याकरणे अत्यन्तं मुख्यः। यथा अस्माभिः तृतीय अध्यायस्य आदौ विभक्ति अर्थबोधिकाः परिभाषाः अधीताः। तत्र षष्ठी पञ्चमी सप्तमी इति विभक्तित्रयम्। षष्ठी स्थाने योगा, तस्मिन्निति निर्दिष्टे पूर्वस्य, तस्मादित्युत्तरस्य इति परिभाषात्रयं विभक्तीनाम् अर्थं ज्ञातुं साहाय्यं करोति। अतः अस्माभिः तत् परिभाषात्रयं पृथक् अधीतं। तदनन्तरं यदा सन्धिसूत्राणाम् अर्थं वयं ज्ञातवन्तः तदा तत्र विभक्तीनां ज्ञानं बहु सुलभतया भवति इति आशयः आसीत्। समानरीत्या अद्यतनपाठे चतस्रः परिभाषाः अस्माभिः पठ्यन्ते। ताभिः किं क्रियते इति चेत् आदेशस्थाननिर्णयः क्रियते। आदेशः कुत्र भवेत्, कस्य वर्णस्य स्थाने आदेशः भवेत् इति बोधयितुम् इमाः चतस्रः परिभाषाः अपेक्षिताः सन्ति। तत्र पूर्वमेव वदामि, यत्र यत्र वयं परिभाषाणाम् अध्ययनं कुर्मः तदा विधिसूत्राणां ज्ञानमपि अपेक्ष्यते। परिभाषासूत्रस्य स्वातन्त्र्येण प्रयोगः न भवति। केनचित् विधिसूत्रेण सह परिभाषाणां प्रभावः द्रष्टुं शक्यते। So you cannot study a paribhasha independently, because a paribhasha doesn't do anything on its own. It only helps in the application of other vidhi sutras. अतः किं भवति, केवलं परिभाषाणाम् अध्ययनं यदा कुर्मः तदा कश्चित् क्लेशः अनुभूयते। विशिष्य ये प्रथमवारं पठन्ति तेषां मनसि कश्चित् भ्रमः भवितुम् अर्हति। इदं सम्यक् नावगम्यते इति स्यात्, तत् चिन्ता मास्तु। प्रथमवारं यदि भवद्भिः पाणिनीयव्याकरणम् अधीयमानमस्ति तर्हि परिभाषाः शृण्वन्तु। यथा यथा वयम् अग्रे गच्छामः तथा एतासाम् अर्थः इतोपि स्पष्टः भविष्यति। तत्र विश्वासं कृत्वा अस्माभिः अग्रे गन्तव्यम्। अतः पूर्णतः नावगम्यते चेत् चिन्ता मास्तु। Try to understand the framework.
as and when we move ahead and we see more and more Vidhi Sutras, then we will be able to appreciate these paribhashas more and more. Right? आदेशः कुत्र भवति इति प्रश्नः. अयं प्रश्नः कदा उदेति इति आदौ ज्ञातव्यम्. एतावत् पर्यन्तम् अस्माभिः किं कृतम्? एकस्य वर्णस्य स्थाने आदेशः इति उच्यते. यथा इकः स्थाने यण्, तत्र स्थानी कः अस्ति? इक् इति एकः वर्णः, इकारः अस्ति. इकारस्य स्थाने यकारः आदेशः भवति. एवमेव एचः अयवायावः इत्यत्र आदेशे वर्णद्वयम् अस्ति, किन्तु स्थानी तु एकवर्णयुक्तः एव एकारः. एकारस्य स्थाने अय् इति आदेशः भवति. झलः यरः द्वे, अत्र क्षम्यताम्, यरः द्वे इति भवेत्. अनचिच इत्यनेन सूत्रेण तत्र यदा द्वित्वं क्रियते अचः परस्य यरः द्वे वा स्तः इत्युच्यते. तत्र यर् इति एकः वर्णः अस्ति, तस्य स्थाने द्वित्वं भवति. एकः पूर्वपरयोः इत्यत्र किं कृतं? तत्र आदौ एकः वर्णः, अन्ते एकः वर्णः, तयोः स्थाने इति विशिष्ट अधिकारम् आश्रित्य अस्माभिः एकादेशः कृतः. तथापि तत्र किम् आसीत्? आत् अचि. आत् इति अवर्णः एकः वर्णः, अच् इत्यत्र अज्वर्णः एकः वर्णः, पूर्वपरयोः स्थाने आदेशः भवति इति. अतः एतावत् पर्यन्तं यद्दृष्टम्, एकाल् स्थानी. एकाल् इत्युक्ते एकः अल् यस्य सः एकाल् इति बहुव्रीहि समासः. स्थानी एकाल् भवति. सो यत्र स्थानिनि एकः एव वर्णः अस्ति तदा तस्य आदेशः भवति इत्युक्ते कुत्र इति प्रश्नः नोदेति. यः अस्ति तस्य स्थाने आदेशः क्रियते. तत्र प्रश्नस्य अवकाशः नास्ति. किन्तु यथा वयम् अग्रे व्याकरणे गच्छामः, अनेकाल् स्थानी अपि भवति. अर्थात् षष्ठी विभक्त्या यः निर्दिश्यते सः स्थानी तस्मिन् एकस्माद् अधिकाः वर्णाः भवितुम् अर्हन्ति. अनेके अलः यस्मिन् सः अनेकाल्. अल् इत्यनेन वर्णः गृह्यते. अ इ उण् इति अकारादारभ्य हलः लकारपर्यन्तं प्रत्याहारः. अल् इत्युक्ते वर्णः. एकः एव वर्णः स्थानी चेत् सः एकाल् इत्युच्यते. स्थानिनि बहवः वर्णाः सन्ति चेत् सः अनेकाल् इति उच्यते. उदाहरणार्थं तद् शब्दस्य अ आदेशः इत्युच्यते. त्यदादीनाम् अः इति सूत्रमस्ति. तत्र तद् इति शब्दः, तस्य स्थाने अकारः आदेशः. त्यदादीनाम् इति षष्ठी. त्यद् तद् यद् एतद् इत्यादि ये शब्दाः सन्ति तेषाम् अकारादेशः भवति. तत्र तद् इत्यत्र तकारः, अकारः, दकारः इति त्रयः वर्णाः सन्ति. अतः अत्र स्थानी अनेकाल् अस्ति. एवमेव अस् धातोः भू इति आदेशः विधीयते. अस्तेः भूः इति सूत्रम्. तत्र अस् इति धातुः अस्ति, तस्य स्थाने भू इति आदेशः. तत्र अस् इत्यत्र अकारः सकारः. अयं स्थानी अपि अनेकाल् अस्ति. अप् शब्दस्य ई आदेशः इत्युच्यते. द्व्यन्तरुपसर्गेभ्यः अपः ईत् इति सूत्रमस्ति. अप् इत्यस्य स्थाने ईकारः आदेशः इत्युच्यते. सखी इति शब्दः,
सखा सखायौ सखायः इति इकारान्तः पुल्लिङ्गः सखि शब्दः तस्य स्थाने अनङ् इति आदेशः उच्यते। अनङ् सौ इति सूत्रमस्ति। सखि इत्यस्य स्थाने अनङ् भवति। अत्र सकारः अकारः खकारः इकारः इति बहवः वर्णाः सन्ति। अत्र सर्वत्र समानतया किमस्ति स्थानिनि बहवः वर्णाः सन्ति। अत्र पश्यन्तु स्थानी एकाल् अस्ति किन्तु अत्र स्थानी अनेकाल् अस्ति। यदा स्थानी अनेकाल् अस्ति तत्र किं करणीयम् इति प्रश्नः। इत्युक्ते यत्र स्थानिनि अनेके वर्णाः सन्ति तत्र सम्भवत्रयं विद्यते। देयर आर 3 ऑप्शन्स। के इति चेत् सम्पूर्णस्य आदेशः। सम्पूर्णः तद् इत्यस्ति। तद् इति सम्पूर्णस्य स्थाने अकारः आदेशः कर्तुं शक्यते। इट इज पॉसिबल टू रिप्लेस तद् completely with a। तद् इति स्थानी अस्ति, अस्तु तस्य स्थाने अकारः इत्युक्ते तद् इति निवार्य तस्य स्थाने अकारः कर्तुं शक्यते। अथवा अन्तिमवर्णस्य आदेशः कर्तुं शक्यते। अत्र कः अन्तिमवर्णः? दकारः अन्तिमवर्णः अस्ति, तस्य स्थाने आदेशः इति वक्तुं शक्यते। अथवा आदिवर्णस्य इत्यपि वक्तुं शक्यते। सामान्यतः वयं दृष्टवन्तः अन्त आदि इति प्रथमवर्णस्य स्थाने आदेशः इत्येवं सम्भवत्रयं विद्यते। So whenever we are trying to replace an anekal sthani with an adesha, okay, now we are not yet worrying about what the adesha is. In general, these are the 3 possibilities. You can either replace the sthani completely, you can replace one letter of the sthani. Which letter? We usually don't pick something randomly from between, either the last letter or the first letter. So these are the 3 possibilities. Unless there is a case where there is a specific mention, for example, tehe iti vishishya uchyate chet ti bhagasya bhavati ityadi. Yatra tatha vishishya nirdeshah nasti tatra evam sambhavatrayam bhavati. Right? And actually in the 4 cases we have seen, all these are there. In some case you replace it fully. In some case you replace the ending letter. In some case you replace the beginning letter. How do we decide that? Iti prashnaha. I request you to please listen to me fully before asking any questions. Okay, please wait. The whole lesson is about this. So please listen, try to understand. It is a new concept. Tadanantaram prashnaha santi chet pritchantu. Idanim prashnan na pritchantu. Tatra sthani ityukte sutrena yaha nirdishtaha. So the sutra says tyadadinam aha. So the tad shabda is anekal. In that I can choose to replace the last letter. But the actual sthani, what is sthani? Shashti nirdishtaha sthani bhavati. Saha anekal asti. Eteshu sarveshu api sthani anekal asti. Etavat jnatam idanim. Anekal ityukte kim? Tatra sthanitvena yaha nirdishtaha tatra ekasmad adhikaha varnaha asti. Evam chet kim karaniyam iti prashnaha. Samanyatah kim bhasate? Yatha atra ikarasya sthane kurmaha evam atra tad iti sampurnasya sthane kurmaha iti bhati, kintu tatha na bhavati. If you take off fully tad, you can no longer even recognize the shabda. Ataha kadachit sampurnasya sthane adeshah bhavati, kadachit anekal sthani asti chedapi tatra ekasyaiva varnasya adeshah bhavati. Tatha asti vyakarane.
कुत्र भवति कथं भवति इत्येव ज्ञातव्यमस्ति। तदर्थं चतस्राः परिभाषाः प्रणीताः सन्ति पाणिनिना। प्रथमाध्याये प्रथमपादे द्विपञ्चाशः त्रिपञ्चाशः चतुःपञ्चाशः पञ्चपञ्चाशः च योगः अत्र अस्ति। So 52, 53, 54, 55 in the first pada of the first chapter of Ashtadhyayi. अलोन्त्यस्य ङिच्च आदेः परस्य अनेकाल्शित् सर्वस्य इति सूत्राणि सन्ति। चत्वारि सूत्राणि सन्ति। चतुर्णाम् अपि सूत्राणां ज्ञानेन एव आदेशः कुत्र भवति इति निर्णयः कर्तुं शक्यते। एकं लघुसिद्धान्तकौमुदी संख्यां पश्यामः चेत् अलोन्त्यस्य इति सूत्रं पूर्वमेव दृष्टं 21। कुत्र दृष्टम् इति यदि स्मरन्ति, संयोगान्तस्य लोपः इति सूत्रस्य प्रसङ्गे अलोन्त्यस्य इति परिभाषा दृष्टा। इदानीम् अस्माभिः गो शब्दस्य सन्धिविषये यदा पठामः तदा 45, 46 अनेकाल्शित् सर्वस्य ङिच्च इति सूत्रद्वयम् अस्मिन् प्रसङ्गे दत्तमस्ति लघुकौमुद्याम्। इतोपि किञ्चिदग्रे हल् सन्धि प्रकरणे, सो सूत्र नंबर 72, तत्र आदेः परस्य इति परिभाषा दीयते। लघुसिद्धान्तकौमुद्यां ग्रन्थकर्तुः आशयः तस्मिन् प्रसङ्गे यदुदाहरणं दीयते तत्र यदपेक्षितं तावदेव उच्यते, सम्पूर्णं नोच्यते इति ग्रन्थस्य शैली। किन्तु अस्माभिः एतेषां चतुर्णां ज्ञानं युगपत् प्राप्नुमः चेदेव कुत्र कस्य प्रवृत्तिः इति वक्तुं शक्नुमः। तदर्थं मया इदानीं सम्पूर्णतः उच्यते। अग्रे यथा यथा वयं पठामः तथा तथा कुत्र कस्य प्रवृत्तिः भवति इति ज्ञातुं शक्नुमः। किमुच्यते एतैः चतुर्भिः सूत्रैः? अलोन्त्यस्य ङिच्च आदेः परस्य अनेकाल्शित् सर्वस्य। सरलानि एव सूत्राणि, क्लेशः इति नास्ति अवगमने। अलोन्त्यस्य इति सूत्रं तु पूर्वमेव दृष्टं। किमुच्यते? षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात्। बै डिफॉल्ट किं भवति? षष्ठीनिर्दिष्टः यः अस्ति स्थानी तस्य अन्तिमवर्णस्य एव आदेशः भवति इति उत्सर्गसूत्रम्। तत्र अस्माभिः उदाहरणमपि दृष्टं। संयोगान्तस्य पदस्य लोपः इत्युच्यते। संयोगान्तं पदं किमस्ति? अभवन्त् इत्यस्ति। भूधातोः लङ् लकारे प्रथमपुरुषे बहुवचने अभवन्त् इत्यस्ति। अत्र इदानीं सुप्तिङन्तं पदम् इति इदं पदं संयोगान्तं पदम्। पदस्य अन्ते नकारतकारयोः संयोगः अस्ति। संयोगान्तस्य पदस्य लोपः इत्युक्ते कस्य लोपः? सम्पूर्णस्य पदस्य लोपः भवति वा? न भवति। कस्य भवति? अन्त्यस्य अलः। द लास्ट लेटर तकारस्य एव लोपः भवति, येन अभवन् इति रूपं सिद्ध्यति। इदम् उदाहरणं दृष्टम्। उत्सर्गः सामान्यनियमः एषः। कः? यः षष्ठीनिर्दिष्टः अर्थात् स्थानी अस्ति तस्य अन्तिमवर्णस्य एव सः आदेशः। लोपः अपि आदेशः। सो तत्र लोपः भवति। समानं बहुत्र दृश्यते। यथा उक्तं तद् शब्दस्य अकारादेशः भवति विभक्तिप्रत्यये परतः इति सूत्रम्। तद् इत्यस्ति। औ इति प्रत्ययः, विभक्तिप्रत्ययः। इदानीं तद् शब्दस्य अकारादेशः इत्युक्ते कस्य भवति? अलोन्त्यस्य इति परिभाषया अन्त्यस्य दकारस्य एव अकारादेशः भवति। So even though the sutra says tyadadinam aha, tyadadi iti ganah, set of words, tyadadigane pathitanam shabdanam akaradeshah bhavati ityukte
सम्पूर्णस्य तत्शब्दस्य स्थाने न भवति। कस्य भवति? दकारस्य स्थाने अकारः भवति। सो त अ औ पुनः सन्धिं कुर्मः चेत् तौ, सः तौ ते इत्यत्र तौ इत्यत्र अयं सन्धिः भवति। सो दकारस्य स्थाने अकारादेशः कथम्? अलोन्त्यस्य इति परिभाषा साहाय्येन. If we don't have this paribhasha, you will have to replace the whole of tad with a. A plus au is au would be the form, which is not the correct form. Okay. एवमेव दिव शब्दस्य औकारः आदेशः भवति इत्युच्यते. दिव औत् इति सूत्रमस्ति. दिवः औत्, दिव शब्दस्य औकारः आदेशः भवति सुप्रत्यये परे. सो दिवस् तत्र किं भवति? अलोन्त्यस्य इत्यनेन अन्त्यस्य वकारस्य स्थाने औकारः भवति. दि औ स्, दि औ इको एणचि इत्यनेन यणिकृते द्यौस्, तत्र विसर्गः भवति द्यौः. दिव इति वकारान्तशब्दः अस्ति, तस्य रूपं भवति द्यौः. कथं? दिवः औकारः आदेशः क्रियते, स च अन्त्यस्य अलः भवति. So the general paribhasha, the utsarga says you will replace only the last letter. You will not replace the complete letter. Okay. Idam tu purvameva drishtam, kintu this is not always. Sarvatra evam na bhavati. अतएव अग्रे इतोपि परिभाषात्रयम् अस्ति, अपवादरूपेण उच्यते. किमुच्यते? द्वितीय परिभाषा अस्ति, not dvitiya in the अष्टाध्यायी order, but आदेः परस्य इति अग्रिम परिभाषा. किमुच्यते? परस्य यद्विहितं तत् तस्य आदेः बोध्यम्. यत्र परस्य आदेशः विधीयते, अर्थात् पंचमी विभक्तौ निमित्तम् उक्त्वा अस्मात् परस्य कस्यचित् आदेशः भवति इत्युक्ते अन्त्यस्य न भवति, अपितु आदेः भवति इति उच्यते. अलोन्त्यस्य इत्यस्य अपवादः. This is an exception because in general whatever is in Shashti, you have to replace the last letter. But this sutra says, if you are operating on a para part, वयं जानीमः पंचमी विभक्तौ निमित्तम् उक्त्वा तस्मात् परस्य कार्यं वक्तुं शक्यते. सप्तमी विभक्तौ निमित्तम् उक्त्वा पूर्वस्य कार्यं वक्तुं शक्यते. यत्र परस्य कार्यं विधीयते तत्र आदेः भवति इति अनेन सूत्रेण उच्यते. उदाहरणं द्वि शब्दात् परस्य अपः ईकारादेशः. प्रथम स्लाइड मध्ये स्थितेषु उदाहरणेषु इदमपि एकम्. किमुच्यते? द्वि इति शब्दः अस्ति, तस्मात् परः अप् शब्दः अस्ति चेत्, सो यु हाव् द्वि एंड अप्. अप इति अग्रे अन्यः प्रत्ययः अपि अस्ति. सो अत्र किं भवति? अन्त्यस्य न भवति, परस्य कार्यं विधीयते. द्विशब्दात् परस्य अपः. सो परस्य कार्यम् इति यत्र उच्यते तत्र आदेः भवति. सो द फर्स्ट लेटर इंस्टेड ऑफ द लास्ट लेटर, because that is the closest to the nimitta. This is pretty intuitive. So if you understand alontyasya, whatever is closer to the nimitta, that is the last letter, we replace. Here, since the nimitta is before, we replace the closest, which is the first letter. So parasya karyam vidhiyate chet आदेः प्रथम वर्णस्य अलः इति ज्ञायते. सो द्वि अप इत्यत्र आदेः अकारस्य स्थाने ईकारादेशः भवति. द्वि ईप द्वीपम्. द्वीप शब्दः एवमेव निष्पाद्यते. कः इति चेत् अपः उभयोः पार्श्वयोः.
सो कश्चित् काचित् नदी भवति, तत्र उभयोः पार्श्वयोः प्रवहति, तदा तत् द्वीपः इत्युच्यते। तत्र द्वि शब्दः अस्ति, अप् शब्दः अस्ति। सो द्वि टु अप् इत्यस्य जलम् इत्यर्थः। एवं द्विशब्दात् परस्य अपः ईकारादेशः इत्युक्ते आदेः परस्य इति परिभाषया आदेः अकारस्य स्थाने ईकारः भवति। द्वि ईप द्वीप। यदि अन्त्यस्य भवति किं भवति? द्व्यपि इति रूपं स्यात्, इफ् यु आर् रिप्लेसिंग द लास्ट वन, राइट? सो ज्य शब्दात् परस्य ईयसः आकारादेशः। ईयस् इति कश्चित् प्रत्ययः अस्ति, तद्धितप्रत्ययः अस्ति। यथा तरप् तमप् इति प्रत्ययद्वयम् अस्ति, कंपैरेटिव सुपरलेटिव। समाने अर्थे ईयस् इष्ठ इति पदद्वयम् अस्ति। गरीयान् गरिष्ठ, कनीयान् कनिष्ठ इत्यादि। ईयस् ईयसुन् इति प्रत्ययः, इष्ठन् इति प्रत्ययः। तस्य ईयस् इत्यस्य स्थाने आकारादेशः उच्यते कदा? ज्य शब्दात् परस्य। So if you have jya plus es, es is to be replaced by akara. So what do we replace? Not the last letter, we replace the first letter. Why? Adehe parasya. Parasya karyam vidhiyate chet adima varnasya bhavati, tada jya ayas jyayas jyayan jyeshthaha iti asti. So Jyayan is the older or the bigger. Jyeshtha is the biggest or the eldest. Sri Ramaha Jyeshthaha. Balaramaha Krishnat Jyayan. He is older to Krishna. So Jyayas shabde iyas ityasya sthane akaraha adehe ikarasya sthane akaraha bhavati. आस् शब्दात् परस्य आनस्य ईकारादेशः। आन इति प्रत्ययः अस्ति, तस्य ईकारादेशः इत्युच्यते। सो यु हैव आस् प्लस आन। तत्र ईकारः कस्य भवति? आदिवर्णस्य आकारस्य। आसीनः। आसीनम् अम्बुदश्यामम् आयताक्षम् अलङ्कृतम् इति प्रसिद्धः श्लोकः। आसीनः नाम उपविष्टः इत्यर्थः। तत्र शानच् प्रत्ययः, यथा कुर्वाणः, पचमानः इत्यादि। आन इति प्रत्ययः आसान इति भवेत्, किन्तु विशिष्टमस्ति आसीन इति भवति। कथं भवति? आदेः परस्य इत्यनेन आदेः वर्णस्य ईकारादेशः भवति। So what does Adeh Parasya say? Wherever we are applying the Adesha to the para portion, saying Parasya Karyam. So when do we say Parasya Karyam? When there is a nimitta in Panchami. So Dvishabdat, Jya Shabdat, As Shabdat, Parasya. Whenever there is a nimitta in Panchami, we say that which follows this nimitta will get the Karya. So in such a context, where the karya is on the para, what will be replaced is the first letter of the sthani instead of the last letter. So Utsarga Alontyasya says replace the last letter. Adeh Parasya will block that and say, if you are operating on the para portion, replace the first letter instead of the last letter. So you have Alontyasya, you have Adeh Parasya. Right? So in both these cases, you are replacing only one letter, either the last letter or the first letter. Okay. So in these cases, we didn't see what is the Adesha. These two are generally saying something. Now comes the next one. It says, Anekal Shit
sarvasya. So he brings in the third dimension, sarvasya adeshaha. Replace the complete sthani. When we have seen both, aloantyasya drishtam adeh parasya iti drishtam. Kada sarvasya sampurnasya sthaninah adeshah bhavati iti chet adeshe adeshah vishishtah asti chet. Now you have to check what kind of an adesha it is. यदि आदेशः अनेकाल अस्ति अथवा षित् आदेशः अस्ति, अनेकाल यः आदेशः षित् च सः सर्वस्य आदेशः भवति. भागद्वयमस्ति अत्र. अनेकाल आदेशः सर्वस्य भवति, षित् आदेशः सर्वस्य भवति इति भागद्वयमस्ति. प्रथमं किम् अस्ति? अनेकाल. अनेकाल इत्युक्ते किं? पूर्वमपि दृष्टं. न एकः अनेकः, अनेकः अल्यस्य. सो यत्र आदेशे अनेकाल्त्वम् अस्ति. Previously we saw the sthani. All these paribhashas kick in only when the sthani is anekal. If the sthani is ekal, you don't have anything to think. Etat kimapi karaniyam nasti. स्थानिनि एकः एव वर्णः अस्ति चेत् तस्यैव आदेशः भवति. तत्र चिन्तयितुं किमपि नास्ति. यदा स्थानिनि बहवः वर्णाः सन्ति तदा प्रश्नः भवति. इदानीम् अत्र किमुच्यते? अनेकाल आदेशः. यदि आदेशः अपि अनेकाल अस्ति, स्थानिनि बहवः वर्णाः सन्ति तद् ज्ञातम्. आदेशे अपि यदि बहवः वर्णाः सन्ति तदा इदानीं किञ्चित् फ्लाश्बैक् कुर्मः. अत्र पश्यामः चेत् एतावत् पर्यन्तं यद्दृष्टम् ईकारः, आकारः, ईकारः, इतः पूर्वमपि यद्दृष्टम्. सो लोपः, लोप इस् ट्रीटेड् एन् अल् आदेश. तद् अकारादेशः, औकारादेशः, एतावत् पर्यन्तं यद्दृष्टं तत्र सर्वत्र आदेशः एक एव वर्णः आसीत्. इदानीं किमुच्यते? यदि आदेशे बहवः वर्णाः सन्ति, अनेकाल आदेशः अस्ति चेत् स्थानिनं पूर्णं प्रेषयित्वा सः आदेशः भवति. यथा अस् धातोः भू आदेशः इत्युच्यते. अस्तेः भूः. तत्र अस् इति आदेशः, त इति प्रत्ययः. अस् धातोः स्थाने भू इति आदेशः. भू इति कीदृशः? भकारः, ऊकारः, वर्णद्वयमस्ति, एकः वर्णः नास्ति. अतः सम्पूर्णं स्थानिनं सम्प्रेष्य तस्य स्थाने आदेशः भवति. So as is completely replaced by bhu if the adesha has multiple letters. Then it will completely replace the sthani. Whatever the number of letters in the sthani, it is fully replaced by the adesha. Asadhatoho bhu ityukte bhutah iti bhavati. Asadhatoho kta pratyye रूपं तु भूत. पंचभूतानि भूत्र प्रसिद्धः शब्दः. तत्र अस् धातुः अस्ति चेत् तस्य भू इति आदेशः भवति. So this one, this anekal, whether it is for the purva or for the para, yatha adantadangat parasya bhisah ais adeshah akarantam angam. So anga for now, for example, Rama. So pratipadikam. So akarantadangat parasya bhis ityasya sthane ais adeshah ityuchyate. Now this is the parasya adesha, right? So parasya api, if the adesha has multiple letters, ais ityatra aikaraha sakaraha asti, ataha सर्वादेशः भवति. सर्वादेशः इत्युक्ते भिस् इत्यत्र भ ईस् इति त्रयः वर्णाः सन्ति. तेषां त्रयाणां समुदायस्य स्थाने ऐस् इति आदेशः भवति.
रामा ऐस् रामैस् रामैः इति रूपं सिद्ध्यति. सो अनेकाल् आदेशः चेत्, if the adesha has multiple letters, whether it is for the purva or for the para. So in this case, overruling alontyasya, in this case overruling adeh parasya, it will simply replace the complete sthani. आदेशे बहवः वर्णाः सन्ति चेत् सर्वस्य आदेशः भवति इति अनेकाल्शित् सर्वस्य इति सूत्रेण उच्यते. Okay. So we have seen one part of this. अनेकाल् अंशः दृष्टः. षित् इति अपरः अंशः अस्ति. किम्? अत्र किमस्ति? अनेकाल् आदेशः. So the adesha in both these cases, भू इत्यत्र भकारः उकारः, ऐस् इत्यत्र ऐकारः सकारः. So you have to check the adesha here. Similarly, अग्रे षित् इत्युक्तम्. षित् इत्युक्ते ष इत् यस्य सः, यस्य आदेशस्य शकारः इत् संज्ञकः अस्ति. इत् संज्ञा तु स्मर्तव्या सर्वत्र व्याकरणे हलन्त्यम् इति दृष्टम्. So any adesha which has a shakara as it. उदाहरणार्थम् इदं शब्दस्य इष् इति आदेशः क्रियते. इष् इति आदेशः तत्र शकारस्य हलन्त्यम् इत्यनेन इत्संज्ञा भवति लोपः. So the actual adesha is only ikar. शकारस्य इत्संज्ञा भवति केवलम् इकारः आदेशः अस्ति, किन्तु सः षित् अस्ति. This has been marked by a shakara. तदा किं भवति? इदं तः, तस् इति तद्धित प्रत्ययः वयं जानीमः. गृहतः, नगरतः इत्यादि पञ्चम्यर्थे प्रत्ययः भवति. इदं शब्दः अस्ति, तस्य स्थाने इ इति आदेशः. इदं शब्दं पूर्णं निवार्य तस्य स्थाने इ इति आदेशः भवति. इतः, ततः, इतः. इतः नाम अस्मात् प्रदेशात् इत्यर्थः, from here. So it is actually derived from the word idam. So idam इत्यस्य स्थाने इकारादेशः. अयं अनेकाल नास्ति. This is not an anekal adesha. It has only one letter. So it should ideally have been only the last letter adesha. अलोन्त्यस्य इत्यनेन केवलम् अन्त्यस्य स्थाने प्राप्नोति, किन्तु अत्र षित् अस्ति. That is why the shakara has been added there, to make sure that it forcibly replaces the complete idam and you get itaha. एवमेव अष्टन् शब्दात् परस्य जसः औष् आदेशः इत्युच्यते. अष्टन् शब्दः अस्ति, जस् इति प्रत्ययः अस्ति. जस् इति प्रथमा विभक्तौ बहुवचन प्रत्ययः. जकारस्य इत्संज्ञा भवति. अस् इति प्रत्ययः. तस्य स्थाने औष् इति आदेशः. वस्तुतः अत्रापि शकारस्य हलन्त्यम् इत्यनेन इत्संज्ञा भवति. औकारः आदेशः. सो आदेः परस्य इति कुर्मः चेत् केवलम् अकारस्य स्थाने औकारः क्रियते, किन्तु तत् नेष्यते पाणिनिना. अत एव तत्र शकारं योजयति. शकारः इत्संज्ञकः अस्ति चेत् सर्वादेशः भवति. So because of this shit, au is able to replace the complete as. So whenever something is marked with shakara as it, an adesha is marked by an it shakara, shit. यदि आदेशः षित् अस्ति, षित् आदेशः कः? इष् इत्यत्र वस्तुतः इकार आदेशः, शकारः इत्संज्ञकः. औष् इत्यत्रापि औकारः आदेशः, षित् अस्ति. सो षित् आदेशः अस्ति चेत् सर्वादेशः भवति. So
there are two cases in which the adesha can completely replace the sthani. One, the adesha has multiple letters. Second, it has only one letter, but it is marked, assisted by a shakara. Shit bhavati. So anekal shit sarvasya ityanena sarvadeshah vidhiyate. ज्ञातम्? इदानीम् अन्तिमं प्रति गच्छामः. अन्तिमपरिभाषा अस्ति ङिच्च. ङिच्च इति वस्तुतः वयम् अष्टाध्यायी क्रमं पश्यामः चेत् अलोन्त्यस्य ङिच्च आदेः परस्य अनेकाल्शित् सर्वस्य इति क्रमः. सो ङित् इत्यनेन किम् उच्यते? ङित् आदेशः अनेकाल् अपि अन्त्यस्य एव स्यात्. ङित् आदेश becomes an antadesha even if it has multiple letters. So ayam to anekal ityasya apavadah bhavati. Sakhi shabdasya anang iti adeshah vidhiyate. Tatra vastutah an iti adeshah. So sakhi सुप्रत्यये परे अन् इति आदेशः. आदेशः वस्तुतः अत्र अनेकाल् आदेशः. इट् हेस् अकार एंड नकार. तेन किं भवति? अनेकाल्शित् सर्वस्य इति कुर्मः चेत् पूर्णस्य सखि शब्दस्य स्थाने अन् इति आदेशः भवेत्. किन्तु अत्र किमस्ति? ङित् अस्ति. पूर्वतने किं जातम्? एकः एव वर्णः अस्ति चेदपि शकारम् आश्रित्य सर्वादेशः कृतः. अत्र अनेके वर्णाः सन्ति चेदपि ङकारः इत्संज्ञकः अस्ति इत्यतः केवलम् अन्तिमवर्णस्य आदेशः भवति. सखी इत्यत्र इकारस्य स्थाने अन् इति आदेशः सखन् इति भवति. अग्रे प्रक्रिया अस्ति. सखा इति रूपं सिद्ध्यति. मातृ शब्दस्य आनङ् इति आदेशः क्रियते. इदं तु वस्तुतः द्वन्द्व समासे भवति. अग्रे पितृशब्दः अस्ति. माता च पिता च इत्यस्ति. वयं जानीमः समासे प्रातिपदिकरूपं स्वीकरणीयं. प्रातिपदिकं किम् अस्ति? मातृ पितृ. तर्हि किं भवेत्? मातृपितरौ इति भवेत्. किन्तु रूपं किमस्ति? माता पितरौ. तत्र माता इति प्रथमा विभक्त्यन्तं न, मातृ इति प्रातिपदिकं. तस्य आन् इति आदेशः. यथा अत्र अन् इति आदेशः, अत्र आन् इति आदेशः. सः कस्य भवति? अन्त्यस्य भवति. किमर्थं? ङित् आदेशः. सो मात् आन् पितरौ. मातान् इत्यत्र नकारस्य लोपः. यथा राजन् पुत्र राजपुत्र, नलोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः. एवम् अत्रापि नलोपे कृते माता पितरौ इति भवति. सो अत्र ङित् आदेशः अन् आन् इति उभयमपि ङित् आदेशः. अतः अनेकाल् चेदपि अन्त्यादेशः एव भवति, न तु सर्वादेशः. एतदर्थं विशिष्य ङिच्च इति सूत्रं निर्मितम्. अत्र उभयत्र आनङ् अनङ् इत्यत्र यः अकारः अस्ति सः केवलम् उच्चारणार्थः. इट् इस् नाट् अ पार्ट् आफ् द आदेश. अन इति आदेशः न, अकारः उभयत्र उच्चारणार्थः. सो अन् आन् इति आदेशः भवति. तेन किं जातम् इदानीं? द नार्मल् रूल् इस्, if the adesha is a single letter, it will replace either the ending letter by alontyasya or the starting letter by adeh parasya. If the adesha has multiple letters, it will replace the whole thing by anekal shit sarvasya. So this is the general rule. Now, if we want a reversal of it, that is anekal api
सर्वादेशः मा भूत् इति पाणिनिः चिन्तयति चेत् तत्र ङकारं योजयति, ङिच्च इति अन्त्यादेशः भवति। एकः एव वर्णः अस्ति चेदपि सम्पूर्णस्य आदेशः भवेत् इति यत्र पाणिनिः इच्छति तत्र शकारं योजयति, तेन सह सर्वादेशः भवति। तर्हि इदानीम् एताः चतस्रः परिभाषाः सन्ति, परस्परं तत्र बाध्यबाधकभावः अस्ति। कथम्? अलोन्त्यस्य इति उत्सर्गसूत्रम्, तत्र किमपि नोच्यते, देर् आर् नो कण्डीशन्स्, इट् सिम्प्लि सेस् आदेश रिप्लेसस् द लास्ट् लेटर्, अतः इदम् उत्सर्गसूत्रम्। तदनन्तरं किमुच्यते? परस्य सह आदेशः चेत् आदेः भवति इत्युच्यते, इदम् अलोन्त्यस्य इत्यस्य बाधकं भवति। सो अत्रापि आदेशः कीदृशः इति नोच्यते, इट् सिम्प्लि सेस् परस्य यदि आदेशः तर्हि आदेः भवति। सो दिस् वन् विल् ब्लाक् अलोन्त्यस्य। तदनन्तरम् अनेकाल्शित् सर्वस्य इति सूत्रम् आगच्छति, तेन उभयोः बाधः क्रियते. So it doesn't care about either of these, it will assert itself. If the adesha is anekal, if it has multiple letters, or if it has shakara as it will overrule both of them and it will become a sarvadesha. It will replace the complete sthani. Itopi balavat sutramasti ङिच्च, ङित्तादेशः अनेकाल् अस्ति चेदपि अन्त्यस्य एव भवति, सर्वस्य न भवति। अतः ङिच्च इति अनेकाल्शित् सर्वस्य इत्यस्य अपवादः। So the strongest is ङिच्च, after that you have अनेकाल्शित् सर्वस्य। एतत् नास्ति चेत्, अर्थात् आदेशः ङित् नास्ति, शित् नास्ति, अनेकाल् नास्ति चेत् तदनन्तरम् अन्त्यस्य वर्णस्य वा आदेः वर्णस्य वा इति चिन्तनं करणीयम् इति परिभाषाणां परस्परं सम्बन्धः। कथम्? इदानीं यत्र कुत्रापि वयं आदेशम् एकं पश्यामः, तत्र कथं निर्णयं कुर्मः इति चेत्, so there is a small flow chart. So before that, how do we know that sh is it in ishadesha? Halantyam. Purvamev drishtam. Upadeshe antyam hal. In any upadesha, upadeshaha dhatu sutra ganonadi vakyalinganushasanam agama pratyaya adeshaha. आदेशे अन्तिमः वर्णः हल् वर्णः अस्ति चेत् तस्य इत्वं भवत्येव हलन्त्यम् इत्यनेन। ओके, ङित् इत्युक्ते किं? यत्र ङकारः इत्संज्ञकः अस्ति, यथा अनङ् इत्यत्र अन्ते विद्यमानस्य ङकारस्य हलन्त्यम् इत्यनेन इत्संज्ञा भवति। Okay, so there is a small flow chart. If you want to work out, कुत्रापि दीयते, इदानीं यथा अद्यतन अभ्यासं दर्शयामि आदौ, अनन्तरम् इदं पश्यामः। तुमुन् प्रत्यये परे ब्रू धातोः वच् आदेशः। एतावता तु प्रायः सर्वेषां विभक्तिविषये सन्देहः न स्यात् इति मन्ये। तुमुन् प्रत्यये परे इत्यस्य कः अर्थः? तुम्, तुमुन् इत्यस्ति, so you can add तुमुन्। तुमुन् प्रत्यये परे इत्युक्ते you have to put a plus and put here. कः अस्ति? ब्रू धातुः अस्ति। ब्रू धातोः इदानीं वच् इति आदेशः करणीयः। कस्य भवति? सम्पूर्णस्य भवति वा, अन्तिमवर्णस्य भवति वा, आदिवर्णस्य भवति वा इति प्रश्नः। एवमेव सर्वत्रापि। कथं तत्र निर्णयः कर्तव्यः इति चेत्, तत्र प्रथमं किं द्रष्टव्यं? ङित् अथवा शित् आदेशः वा इति चिन्तनीयम्। These are the most powerful, right? If it is ङित् or shit, you don't need to worry about anything else. So ङित् अथवा शित् आदेशस्य अन्तिमः वर्णः ङकारः अस्ति वा शकारः अस्ति वा इति चिन्तनीयम्।
नकारः अस्ति चेत् सः ङित् आदेशः, शकारः अस्ति चेत् षित् आदेशः। यदि आम् इति उत्तरम्, if you say it is ङित् or षित्, then your work is over. ङित् चेत् ङिच्च इति अन्त्यादेशः भवति, षित् चेत् अनेकाल् षित् सर्वस्य इति सर्वादेशः भवति। समाप्तं कार्यम्। अग्रे अन्यत् किमपि चिन्तनीयं नास्ति। आदेशः ङित् अथवा षित् अस्ति चेत् तत्र आम् इति यदि उत्तरं तर्हि तत्र स्थानं लब्धम्। ङित् चेत् ङिच्च इति अन्त्यस्य वर्णस्य आदेशः, षित् चेत् अनेकाल् षित् सर्वस्य इति सर्वस्य आदेशः भवति। यदि न इति उत्तरम्, आदेशः यथा ब्रू धातोः वच् आदेशः, तत्र किमस्ति इति चेत् तत्र ङित् अपि नास्ति, षित् अपि नास्ति। तर्हि किं करणीयम् इति चेत् एकाल् अथवा अनेकाल् इति चिन्तनीयम्। So the next question should be, does the adesha have a single letter or many letters? सः द्वितीयः प्रश्नः। एकाल् अस्ति वा अनेकाल् अस्ति वा? वच् व अच् अनेकाल् अस्ति। यदि अनेकाल् अस्ति इति उत्तरं भवति तर्हि अनेकाल् षित् सर्वस्य इत्यनेन सर्वादेशः भवति इति उत्तरम्। यदि अनेकाल् न एकाल् अस्ति तदा इतोपि एकः प्रश्नः प्रष्टव्यः, परस्य आदेशः वा? अस्मात् परस्य आदेशः भवति इति अस्ति वा इति द्रष्टव्यम्। यदि आम् तदा किं भवति? आदेः परस्य इत्यनेन आदेः आदेशः भवति। यदि अत्रापि न इति उत्तरं तदा अलोन्त्यस्य इति अन्त्यादेशः भवति। सो सर्वदा उत्सर्गस्य किम् अप्लिकेशन् अन्ते एव भवति। सर्वेषाम् अपवादानां स्थानं प्रकल्प्य यत् अवशिष्टमस्ति तद् उत्सर्गस्य भवति। So alontyasya, even though it is the default sutra, it is not the first one we should think of. आदौ एते प्रश्नाः प्रष्टव्याः, अत्र सर्वत्रापि एतादृशम् उत्तरं भवति चेदेव अलोन्त्यस्य इति प्रवृत्तिः भवति। इदं दृष्ट्वा, please follow this, especially if you are studying this for the first time. Don't worry too much, just keep answer this. So I hope you all know flowchart. So this is the question. If the answer is this, you have to go this way. If the answer is no, you have to go this way. एवं क्रमेण अत्र आदेशं दृष्ट्वा तत्र निर्णयः कर्तव्यः भवति। ओके, अस्तु, अत्र अद्य कालः अतीतः, अतः समापयामि। कृपया मुद्रणं पुनरेकवारं शृण्वन्तु। यदि इतोपि प्रश्नाः सन्ति निश्चयेन अग्रिम वर्गे उत्तरं दास्यामि। अहमिदानीं दातुं नेच्छामि। I know this concept will take time to sink in, okay, because it's like 4 different things, but this is how Vyakarana works. It's a very beautiful example of how it's not a simple one, but it's a very beautiful system which covers all possibilities. Okay. उदाहरणं मया एकं दर्शितमेव। ब्रू धातोः वच् आदेशः इत्युच्यते। तत्र ङित् नास्ति, षित् नास्ति, सो उत्तरम् अस्ति न। अतः द्वितीयः प्रश्नः चिन्तनीयः, एकाल् उत अनेकाल्, कः आदेशः? आदेशः एकाल् वा अनेकाल् वा इति प्रश्नः। तदा अनेकाल् इति उत्तरम् आगतम्, अतः सः अनेकाल् षित् सर्वस्य इति सर्वादेशः भवति। उत्तराणि तु स्थाप्यन्ते एव। आमां, यथा सर्वेषां गृहकार्याणाम् उत्तराणि स्थाप्यन्ते, एवम् एतेषामपि उत्तराणि स्थाप्यन्ते एव। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अपरञ्च तत् ओमाङ्गोश्च इति विषये
छात्राः सिद्धाः सन्ति। अद्य तु समयः अतीतः, क्षन्तव्याहम्। सोमवासरे तस्य विषये करिष्यामः।